श्री संकष्टमोचन स्तोत्र सिंदूरपूररुचिरो बलवीर्य सिंधुः बुद्धि प्रभावनिधिरद्भुत वैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मरकट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छित सिद्धिवृद्धिं सम्मोदक प्रिय उपैति परं प्रहर्षम् रामायण श्रवणतः पठतां शरण्यः श्रीभारत प्रवर युद्धरथोद्धतश्री पार्थैककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्षभरणः शरणं ममास्तु जङ्घाल जङ्घ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्री प्राकम्प निर्विभुजुर्दं चतुर्भुतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यत भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानल दीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यत वारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्ज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं संकष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचन स्तोत्रं शङ्कराचार्य भिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्री हनुमत स्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजाम्
विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दृशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्री पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीरामकीर्तित पराक्रमणोद्धवश्री प्राकम्प निर्विभुजुर्दं चतुर्भुतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात्
वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्री पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं मम जङ्घालजङ्घ उपमाति विदूरवेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्री प्राकम्पनिर्विभुजुर्दं चतुर्भुतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं
मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्री पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं मम जङ्घालजङ्घ उपमाति विदूरवेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्री प्राकम्पनिर्विभुजुर्दं चतुर्भुतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय
दाम्पत्यदीर्घसुख सर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकष्टमोचन स्तोत्रं शंकराचार्य भिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्री हनुमत स्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोज भक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छित सिद्धिवृद्धिं सम्मोदक प्रिय उपैति परं प्रहर्षम् रामायण श्रवणतः पठतां शरण्यः श्रीभारत प्रवर युद्धरथोद्धत श्री पार्थेयकेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्ष भरणः शरणं ममास्तु जङ्घाल जङ्घ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्री प्राकम्प निर्विभुजुर्दं चतुर्भूतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः
श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तवशतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दृशति वाञ्छित सिद्धिवृद्धिं सम्मोदक प्रिय उपैति परं प्रहर्षम् रामायण श्रवणतः पठतां शरण्यः श्रीभारत प्रवर युद्धरथोद्धतश्री पार्थेककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्ष भरणः शरणं ममास्तु जङ्घाल जङ्घ उपमाति विदूर वेगो मुष्टि प्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्री प्राकम्प निर्विभुजुर्दं चतुर्भूतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी
श्रीराघवेन्द्र परिरम्भवरप्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्ज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तु ते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तु ते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तु ते दुष्टरोगान् हन हन रामदूत नमोऽस्तु ते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्री
पार्थैककेतन कराल विशाल मूर्तिः उच्चैर्घना घन घटा विकटाट्टहासः श्रीकृष्ण पक्षभरणः शरणं ममास्तु। जङ्घाल जङ्घ उपमाति विदूर वेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीराम कीर्तित पराक्रमणोद्धव श्री प्राकम्प निर्विभुजुर्दं चतुर्भूतयेनः सीतार्तिदारण पटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवर प्रसादः वर्णीश्वरः सविधि शिक्षित कालनेमिः पञ्चाननोपनयतां विपदो दिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्ज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि। मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः सङ्कष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहवप्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मर्कट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती
काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दृशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्री पार्थेककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरिमूर्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्री प्राकम्पनिर्विभुजुर्दञ्चतुभूतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वर्णीश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षोगणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्ज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात् मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष श्रियं दत्त्वा च मां भर सिन्दूरपूररुचिरो बलवीर्य सिन्धुः बुद्धिप्रभावनिधिरद्भुतवैभवश्री दीनार्तिदावनदहो वरदो वरेण्यः
संकष्टमोचन विभुस्तनुतां शुभं नः सोत्साहलङ्कितमहार्णव पौरुषश्री लङ्कापुरी प्रदहन प्रथित प्रभावः घोराहव प्रमथितारिचय प्रवीरः प्राभञ्जनिर्जयति मरकट सार्वभौमः द्रोणाचलानयन वर्णित भव्यभूतिः श्रीराम लक्ष्मण सहायक चक्रवर्ती काशीस्थ दक्षिण विराजित शोधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनं स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतश्री पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटा विकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमाति विदूरवेगो मुष्टिप्रहार परिमूर्छित राक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्री प्राकम्पनिर्विभुजुर्दं चतुर्भुतयेनः सीतार्तिदारणपटुः प्रबलः प्रतापी श्रीराघवेन्द्र परिरम्भवरप्रसादः वर्णीश्वरः सविधि शिक्षितकालनेमिः पञ्चाननोपनयतां विपदोदिदेशम् उद्यतभानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षो गणः समवरतोद्यतवारिदोद्भरवतरः प्रोच्चैर्गदा विभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो विपदभञ्जनः रक्षः पिशाच भयनाशन नामयादि प्रोज्ज्वैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकर्णं विजयप्रदानं सङ्कष्टमोचन विभोस्तवनं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोरथाप्तिं श्रीमारुतेः स्तव शतावृत्तिरातनोति स्तोत्रं य एतदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कष्टमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितं श्रीहनुमतस्तोत्रम् अक्षादिराक्षसहरं दशकण्ठदर्प निरमूलनं रघुवराङ्घ्रिसरोजभक्तं सीताविषह्य घनदुःखनिवारकं तं वायुः सुतं गलितभानुमहं नमामि मां पश्य पश्य दयया निजदृष्टिपाते मां रक्ष रक्ष परितो रिपुदुःखपुञ्जात् वश्यं कुरु त्रिजगतां वसुधाधिपानां मे देहि देहि महतीं वसुधां श्रियं च आपदभ्यो रक्ष सर्वत्र आञ्जनेय नमोऽस्तुते बन्धनं छेदया भुक्तं कपिवर्य नमोऽस्तुते देहि मे सम्पदो नित्यं त्रिलोचन नमोऽस्तुते दुष्टरोगान् हन हन रामदूत नमोऽस्तुते उच्चाटय रिपून् सर्वान् मोहनं कुरु भुभुजां विद्वेषिणो मारयत्वं त्रिमूर्त्यात्मकं सर्वदा सञ्जीव पर्वतोद्धार मम दुःखं निवारय घोरानुपद्रवान् सर्वान् नाशयाक्ष्यासुरान्तक एवं स्तुत्वा हनुमन्तं
नरः श्रद्धा समन्वितः पुत्रपौत्रादिसहितः सर्वान् कामान् वाप्नुयात्। मर्कटेश महोत्साह सर्वशोकविनाशक शत्रून् संहर मां रक्ष्य श्रियं दत्त्वा च मां भर।